श्री गुरुभ्यो नमः। हरि ओम गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पतः शृण्वन्नोतिभिः सीदसाधनम् गणो देवी सरस्वती वाचेभिर्वाजिनीपते धेनामवित्रयवतो गणेशाय नमः। सरस्वत्यै नमः। श्रीगुरुभ्यो नमः। हरिः ओम्। प्रातरग्निं भ्रातरिन्द्रगुं हवामहे प्रातर्मित्र अरुणः प्रातरश्विनः प्रातर्जितं भूषणं ब्रह्मणस्पतिं प्रातः सोमवतरुद्रगुं हुवेम प्रातर्जितमगमुग्रगुं हुवेम वयं पुत्रमतिथेर्ह्यो विदर्थात् आर्द्रश्चिद्ध्यं मन्यमानस्तुरश्च राजा चिद्ध्यं भगं भक्षेभ्यः भगप्रणेधर्भगः सत्यराजः भगेमान् धियमुत वदतन्नः भगप्रणोजनयगो विरश्वैः भगप्ररवर्रवन्तः स्यामः उतेदानीं भगवन्तः स्यामः उत प्रबुद्धोदमध्येन्न उदोदिता भगवन् सूर्यश्च वयं देवानागुं सुमतौ श्यामः भग एव भगवागुमस्तु देवाः तेन भयं भगवन्तः स्यामः त्वं त्वावगः सर्वहिज्यो हविमि क्षणो भगपुरयेताववेह समद्भरा योषसो नमन्था दधिघ्रावे वशुचये पदाय अर्वाचीर्णं वसुविधं वहन्नः रसमिवाश्वावाजिनः वहन्तुरश्वावतेर्गौमतेर्न उषासः वीरवतेर्सतमुच्छन्तु भद्राः धृतं दुहानागं विश्वथप्रवीराः योऽयं पादस्वस्तभः सदानः यो वा आग्नेर्भागिरगुं सन्तमता भागुं सुगीर्षति अभागमग्नेतं कुरु मामग्नेर्भागिनं कुरु। ॐ योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमा वापां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति एवं भेद योपामायतनं वेद आयतनवान् भवति अग्निर्वापामायतनम् आयतनवान् भवति योऽग्नेरायतनं वेद आयतनवान् भवति आपो वाग्नेरायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति वायुर्वापामायतनम् आयतनवान् भवति यो वायोरायतनं वेद आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति असो वै तपन्नपामायतनम् आयतनवान् भवति यो मुष्यतपत आयतनं वेद आयतनवान् भवति आपो वा अमुष्यतपत आयतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति चन्द्रमा वापामायतनम् आयतनवान् भवति यश्चन्द्र
चन्द्रमसायतनं वेद आयतनवान् भवति आपो वै चन्द्रमसायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति नक्षत्राणि वापामायतनम् आयतनवान् भवति यो नक्षत्राणामायतनं वेद आयतनवान् भवति आपो वै नक्षत्राणामायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति जन्योपामायतनम् आयतनवान् भवति यः पर्जन्यस्यायतनं वेद आयतनवान् भवति आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति संवत्सरो वापामायतनम् आयतनवान् भवति यत्संवत्सरस्यायतनं वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति एवं वेद सोऽप्सुनामं प्रतिष्ठितां वेद रथ्येन तिष्ठते राजाधिराजाय प्रसीयताहिने नमो वयं वै श्रवणाय कुर्महे तमे कामान् कामकामाय मत्स्यम् कामेश्वरो वै श्रवणो दधातो कुबेराय वै श्रवणाय महाराजाय नमः ॐ कर्मणा न प्रजया धनेन त्यागेनैकेऽमृतत्वमानशो हरेण नाकं निहितं गुहायां विभ्राजते तद्यतयो विशन्ति वेदान्तविज्ञान सुनिश्चितार्थात् सन्न्यासयोगात् हृदयः शुद्धसत्ता हे ब्रह्मलोके धूपरान्तकाले परामृतात् परिमुच्यन्ते सर्वे नखरं विभावं परमेश्वभूतं यत्पुण्डरीकं पुरमध्यसख्यस्थं तत्रापि दग्धं गगनं विशोकस्तस्मिन् यदन्तस्तदुपासितव्यम् यो वेदादौ स्वरप्रोक्तो वेदान्ते स प्रतिष्ठितः तस्य प्रकृतिरेधस्य यः परः स महेश्वरः ॐ सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः श्रीगुरुभ्यो नमः हरिः ओम् गजवदना गजानना गजवदना गजानना गजवदना गजानना गजवदना गजानना गौरी कनया गजानना गौरी कनया गजानना गजवदना
समस्तलोका सुखिनो भवन्तु समस्तलोका सुखिनो भवन्तु शांति शांति शांति। जय बोलो भगवान श्री सत्य साई बाबा जी की।